देखिए अभी दिखा। आवाज सुनाई दे रही है हमारी? ठीक है, शुरू करें। अखंडम सच्चिदानंदम वंदेहम योखिलम जगत चरीकर्ति बरीभर्ति संजरी हर्ति लीलया अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। नमः गुरुभ्यः। परम पूज्यानां पंडित प्रवराणां विविध शास्त्र तत्वज्ञानां शिव सायुज्य प्राप्तवताम् अस्माकं गुरुचरणानां पुण्यस्मृतौ समायोजितायाम् अस्यां व्याख्यानमालायां सर्वादौ मिश्रगुरूणां श्रीचरणेषु साष्टांगान् प्रणामान् विनिवेदयामि। अपि च अस्याः व्याख्यानमालायाः अध्यक्षान् काशी हिंदू विश्वविद्यालयस्य व्याकरण विभागस्य आचार्यान् गुरून् पाण्डेय महोदयान् अपि अहं प्रणमामि। अपि च अत्र सम्बद्धान् सर्वान् अपि विदुषः प्रणम्य भूतिटीकाम् आश्रित्य यथामति स्वविचारान् अत्र समुपस्थापयामि। यद्यपि अहं भूतिटीकायाः तथा पंडितः नास्मि, तथापि एषां स्मृतौ इयं व्याख्यानमाला प्रचलति, तेषां कृपया मया किञ्चित् चिन्तितमस्ति, तदेव अत्र समुपस्थापयामि। परिभाषेन्दुशेखरे अस्ति अन्यतमा परिभाषा, यदागमास्तद्गुणीभूतास्तद्ग्रहणेन गृह्यन्ते इति। अस्याः परिभाषायाः अवतरणम् आचार्यैः नागेशभट्टैः प्रोक्तं प्रणिदापयति इत्यादौ दारूपस्य विधीयमाना घुसंज्ञा दापेः न स्यात् इति। कः अस्य अवतरण ग्रन्थस्य अभिप्रायः इति वयं चिन्तयामः। तत्र प्रणिदापयति इत्यस्मिन् प्रयोगे प्रनिपूर्वकात्
दा धातोः णिचि प्रत्यये पुगागमे अनुबंध लोपे लडादि कार्ये कृते प्रणिदापयति इति स्थितिः भवति। तदनन्तरं नेर गद नद पत पद घुमास्यति हन्ति याति वाति द्रातिप्साति बपति बहति शाम्यति चिनोति देगधिषु च इति सूत्रेण नेः नकारस्य अणकारे कृते प्रणिदापयति इति प्रयोगः सिद्ध्यति। अत्र अणत्वं कथम् इति विचारणीयम् अस्ति। यतोहि अणत्वविधानाय घुसंज्ञा अपेक्षिता अस्ति। घुसंज्ञके धातौ परतः उपसर्गस्थात् निमित्तात् परस्य नेहनस्य अणत्वम् अनेन सूत्रेण विधीयते। तत्र घुसंज्ञा विधायकं सूत्रमस्ति दाधाग्भदाप्। अस्य सूत्रस्य अर्थः अस्ति दारूपाः धारूपाश्च ये धातवः ते घुसंज्ञाः भवन्ति इति। यथा प्रणिदाता इत्यत्र दारूपा दा धातुः अस्ति, तस्य घुसंज्ञा भवति। ततश्च नेर गद नद पद पत इति सूत्रेण तत्र अणत्वं भवति। तेन प्रणिदाता इति प्रयोगः सिद्ध्यति। तथैव प्रणिदापयति इत्यत्रापि धातु अस्ति। तस्मात् अत्रापि दाधाग्भदाप् इति सूत्रेण घुसंज्ञा भविष्यति। ततश्च अणत्वम् अपि भविष्यति। एवं च प्रणिदापयति इति प्रयोगस्य सिद्धौ किमपि बाधकं नास्ति। तर्हि तदर्थम् अस्याः परिभाषायाः का आवश्यकता इति चेत् शृण्वन्तु। दाधाग्भदाप् इति सूत्रस्य व्याख्यानकाले भाष्यकाराः वदन्ति यदि अस्य सूत्रस्य दारूपाः धारूपाश्च ये धातवः ते घुसंज्ञाः भवन्ति इत्यर्थः अङ्गीक्रियते चेत् यथा प्रणिदाता इत्यादौ घुसंज्ञा भवति अणत्वञ्च भवति, तथैव प्रणिधारयति इत्यादौ अपि दारूपा धातुः अस्ति, धारूपा धातुः अस्ति। तर्हि अत्रापि अणत्वं घुसंज्ञा स्यात्, ततश्च अणत्वं स्यात्। तेन प्रणिधारयति इति असाधुः प्रयोगः स्यात्। अतः तैः भाष्ये एकं वार्तिकम् उक्तं समान शब्द प्रतिषेधः। घुसंज्ञायां समाना ये शब्दाः सन्ति तेषां प्रतिषेधः वक्तव्यः। तेन तदनन्तरं तैः उक्तं प्रतिषेधस्य कापि आवश्यकता नास्ति। कुतः आवश्यकता नास्ति? तर्हि तैः उक्तं
एका परिभाषा वर्तते, अर्थवत् ग्रहणे नानर्थकस्य ग्रहणम्। इयं परिभाषा अत्र आगमिष्यति, यतोहि अत्र विशिष्टरूपस्य उपादानम् अस्ति। यथा प्रादुः ढोढ्ये शैस्येषु इत्यस्मिन् वार्तिके इयं परिभाषा गच्छति, तेन अर्थवती ऊढशब्दे परे एव वृद्धिः भवति, न तु अनर्थके। तेन प्रौढः इत्यत्र तु वृद्धिः भवति, किन्तु प्रौढवान् इत्यत्र वृद्धिः न भवति। तथैव अस्मिन्नपि सूत्रे विशिष्टरूपस्य उपादानम् अस्ति, अतः इयं परिभाषा अत्र आगमिष्यति। एवं च दाधाघ्वदाप् इति सूत्रस्य अर्थः भविष्यति अर्थवतः दारूपस्य धारूपस्य च घुसंज्ञा भवति। अर्थवतः दारूपस्य धारूपस्य च घुसंज्ञा भवति इत्यर्थः भविष्यति। एवं च प्रणिधारयति इत्यादौ यः दा शब्दः अस्ति सः अनर्थकः अस्ति, एवं प्रणिधारयति इत्यत्र यः धा शब्दः अस्ति सः अपि अनर्थकः अस्ति। कुतः? तर्हि एका अपरा परिभाषा वर्तते, आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वं न तु आगमरहितस्य। अथवा समुदायो हि अर्थवान् तस्यैकदेशो अनर्थकः इति नियमः अस्ति। तस्मात् दार इदं प्रणिधारयति इत्यत्र दार इति समुदायः अर्थवान् अस्ति, तद् घटकः दा इति अर्थवान् नास्ति। घुसंज्ञा कस्य भवति? यत्र अर्थवत्वमपि भवेत् पुनः दात्वमपि भवेत्। तत्र प्रणिधारयति इत्यत्र दार इत्यत्र अर्थवत्वम् अस्ति, किन्तु तत्र दात्वं नास्ति। यत्र च दात्वम् अस्ति दा इत्यत्र तत्र अर्थवत्वं नास्ति। एवं च अर्थवत् ग्रहण परिभाषया प्रणिधारयति प्रणिधारयति इत्यादौ दाधा इत्यनयोः घुसंज्ञा न भवति, तेन तत्र अणत्वादि कार्यं न भवति। एवं च प्रणिधारयति इत्यादौ दोषस्य वारणेपि अधुना अव्याप्तिः दोषः आगच्छति। यदि दाधाघ्वदाप् इत्यस्मिन् सूत्रे प्रणिधारयति इत्यादौ घुसंज्ञां वारयितुम् अर्थवत् ग्रहण परिभाषायाः प्रवृत्तिं यदि वयं स्वीकुर्मः, तर्हि अर्थवतः दा शब्दस्यैव घुसंज्ञा भविष्यति। तेन प्रणिधारयति इत्यादौ तु दोषस्य वारणं जातं, किन्तु अधुना प्रणिदापयति इत्यत्र दा इत्यस्य घुसंज्ञा न स्यात्। कुतः? प्रणिदापयति इति अवस्थायां नत्वकरणात् प्राक् अत्रापि दाप् इत्येव अर्थवान् अस्ति, यतोहि आगम समभिव्याहारे आगम सहितस्यैव अर्थवत्वम् अस्माभिः अंगीक्रियते। एवं च दाप् इत्येव अर्थवान् अस्ति, तद् घटकः यः दा शब्दः अस्ति
सः अर्थवान् नास्ति। एवं च दाप इत्यत्र दापः घुसंज्ञा भवितुं नार्हति। कुतः? तस्य अर्थवत्वेपि तत्र दात्वं नास्ति। यत्र च दात्वम् अस्ति तद् घटके दा शब्दे तत्र अर्थवत्वं नास्ति। एवं च अर्थवता दा शब्दस्य घुसंज्ञा भवति इति स्वीकारे दापः घुसंज्ञा न स्यात्। तत्र दात्वाभावात् तद्घटकस्य दा शब्दस्यापि घुसंज्ञा न स्यात्। तत्र अर्थवत्वाभावात्। एवं च घुसंज्ञायाः अभावे अत्र नेर गद नद पद पत घुमास्यति हन्ति इति सूत्रेण णत्वं न स्यात्। तेन प्रणिदापयति इति इष्टस्य प्रयोगस्य निष्पत्तिः न स्यात्। अतः इयं परिभाषा आगच्छति। किन्तु आगम समभिव्याहारे आगम सहितस्यैव अर्थवत्वं भवति इति यदा अङ्गीक्रियते तदानीमेव दाप घटकस्य दा शब्दस्य निरर्थकत्वं भवति। किन्तु अत्रैव किं प्रमाणम्? आगम समभिव्याहारे आगम रहितस्य निरर्थकत्वं भवति इत्यत्र किं प्रमाणम्? तर्हि अत्र दाधाग्भदाप् इति सूत्रस्य भाष्यं प्रमाणम् अस्ति। अत्र भाष्यकृद्भिः उक्तं यदि एवं यहापि तर्हि न प्राप्नोति प्रणिदापयति प्रणिधापयति अत्रापि नेतौ दाधौ अर्थवन्तौ इति भाष्यकृद्भिः उक्तं। भाष्यकाराः वदन्ति प्रणिदापयति प्रणिधापयति इत्यादौ दाधौ न अर्थवन्तौ। दापघटकः दा अर्थवान् नास्ति। दापघटकः धा अर्थवान् नास्ति। एवं च अर्थवत्वाभावात् तयोः घुसंज्ञा न भवति इति भाष्यकृद्भिः उक्तम्। तर्हि अनेन भाष्येण किम् आगच्छति? अनेन भाष्येण इदमेव समागच्छति यत् आगम समभिव्याहारे आगम सहितस्यैव अर्थवत्वं भवति। यदि आगम समभिव्याहारे आगम रहितस्य अर्थवत्वं स्यात् तर्हि कथं भाष्यकृद्भिः प्रोक्तं नेतौ दाधौ अर्थवन्तौ इति? तस्मात् दाधाग्भदाप् इति सूत्रस्य यद् भाष्यमस्ति तदेव भाष्यम् अत्र प्रमाणं भवति यत् अर्थवत् आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वं भवति। अपि च स्यासिच सेयुट ताशिषु भावकर्मणोः उपदेशे अज्झन ग्रहदृशां
वा चिणवदिच्च इति सूत्रस्यापि भाष्यं प्रमाणमस्ति यत् आगमसमभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वं भवति। कथम् अस्य सूत्रस्य भाष्यं प्रमाणं? तर्हि अस्य सूत्रस्य भाष्यं वयं विचारयामः। स्यासिच सियुट तासिसु इति सूत्रस्य व्याख्यानकाले भाष्यकृतभिः चिन्तितं यत् अस्मिन् सूत्रे भावकर्मणोः इति सप्तम्यन्तं पदमस्ति। अस्य कः अर्थः? भावकर्मणोः इत्यस्य कः अर्थः? तर्हि तैः एकः पक्षः उक्तः, यथा वर्तमाने लट् इत्यादौ वर्तमाने इति अर्थस्य निर्देशः अस्ति, एवं च वर्तमाने अर्थे लट् भवति इति अस्य सूत्रस्य अर्थः। तथैव भावकर्मणोः इत्यपि अर्थस्य निर्देशः अस्ति। एवं च भावकर्मणोः इति अर्थस्य निर्देशः यदा अङ्गीक्रियते तदा सूत्रार्थः भवति भावे कर्मणि च विद्यमानेषु स्या सिच सीयुट तासिषु परेषु अंगस्य चिणवद्भावः भवति, एतेषाम् इडागमश्च भवति इत्यर्थः स्यात्। एवम् अर्थे स्वीकारे सति भाष्यकृद्भिः प्रोक्तं यदि एवम् अर्थः स्वीक्रियते चेत् स्या सिच तासयः अविशेषिताः स्युः। भावे कर्मणि च वर्तमानाः ये स्यादयः तेषु परतः अंगस्य इडागमः अंगस्य चिणवद्भावः इति अङ्गीक्रियते चेत् स्यादीनां ग्रहणं न संभवति। यतोहि स्या सिच पुनः तास् इति एते त्रयः प्रत्ययाः भावे कर्मणि च न भवन्ति। तस्मात् भावे कर्मणि च विद्यमानयोः स्यादि विद्यमानानां स्यादीनां परतः अंगस्य चिणवद्भावः भवति इत्यर्थाङ्गीक्रियते चेत् स्यादीनां ग्रहणं न स्यात्, केवलं सियुटः एव ग्रहणं स्यात्। यतोहि अयम् आगमः लिङ्गः भवति, लिङ्लकारः भावे अर्थे आगच्छति, कर्मणि च आगच्छति, तस्यैव अयम् आगमः अस्ति। तस्मात् तस्य भावे कर्मणि वा विद्यमानत्वं संभवति, भावकर्मवाचकत्वं संभवति, किन्तु स्यादीनां भावकर्मवाचकत्वं नैव संभवति। एवमेव तर्हि अयं पक्षः त्यक्तः। भाष्यकृद्भिः उक्तं भावकर्मणोः इत्यनेन भावकर्मवाचकस्य प्रत्ययस्य ग्रहणं कर्तव्यम्। तर्हि कः अर्थः? तर्हि उक्तं यदि प्रत्ययस्य ग्रहणं कुर्मः तदा अर्थः स्यात् भावकर्मवाचके प्रत्यये परे, भावकर्मवाचके प्रत्यये परे ये स्यादयः तेषु परतः अंगस्य चिणवद्भावः स्यात् इति। तदा तैः उक्तम् अयमपि अर्थः न संभवति। कुतः? स्यादौ तु दोषः न भविष्यति, तत्र भाविष्यते इत्यादौ भावार्थकः प्रत्ययः अस्ति, ते तस्मिन् परतः स्या अस्ति, तस्मिन् परतः अंगस्य चिणवद्भावः भविष्यति। किन्तु यत्र सियुट् भवति,
भाविशिष्ट इत्यादौ क्लेशः भविष्यति। यतोहि तयुक्तमत्र सीयुडः ग्रहणं न सम्भवति। भावे कर्मणि च यः प्रत्ययः तस्मिन् परतः ये स्यादयः इति अर्थः अङ्गीक्रियते चेत् सीयुटः ग्रहणं न स्यात् इति भाष्यकृद्भिः उक्तम्। कः अभिप्रायः अस्य भाष्यस्य? अस्य भाष्यस्य अयमेव अभिप्रायः यत् आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वं भवति। तस्मात् सीयता इत्यस्यैव अर्थवत्वम् अस्ति, ता इत्यस्य अर्थवत्वं नास्ति। तस्मात् अत्र भावे कर्मणि च यः प्रत्ययः तस्मिन् परतः ये स्यादयः इत्यर्थे स्वीकारे सीयुट् अविशेषितः स्यात् इति भाष्येण इदम् आगच्छति यत् आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वं भवति। तस्मात् स्यसिच सीयुट तासिषु इति सूत्रस्य यद् भाष्यमस्ति भाव कर्म वाचिनी ये स्यादयः इति स्यसिच तासयोः विशेषिताः सीयुट अविशेषितः इति यद् भाष्यमस्ति तद् भाष्यम् अत्र प्रमाणं भवति यत् आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वं भवति। किंच उस्य पदान्तात् इति सूत्रस्य भाष्यमपि प्रमाणमस्ति। आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वम् इत्यस्मिन् न्याये उस्य पदान्तात् इति सूत्रस्य भाष्यमपि प्रमाणमस्ति। कथं प्रमाणमस्ति तर्हि तत्र उस्य पदान्तात् इति सूत्रस्य व्याख्यानकाले अपदान्तात् अवर्णात् उसी परतः पूर्वपरयोः स्थाने पररूपम् एकादेशः स्यात् इति अस्य सूत्रस्य अर्थः विद्यते। तत्र भाष्यकृद्भिः प्रश्नः कृतः अपदान्तात् इति किम्? अस्मिन् सूत्रे अपदान्तात् इति पदं मास्तु। तर्हि यदि अत्र अपदान्तात् इति पदं न स्यात् तदा सूत्रस्य अर्थः भवेत् अवर्णात् उसी परे पूर्वपरयोः स्थाने पररूपम् एकादेशः स्यात् इति। तदा तैः उक्तं का उस्रा कोस्रा इति। अर्थात अपदान्तात् इति पदं यदि अस्मिन् सूत्रे न स्यात् तदा कोस्रा इति प्रयोगस्य सिद्धिः न स्यात्। अत्र का उस्रा इति स्थितिः अस्ति। उस्र शब्दः अभ्युत्पन्न शब्दः अस्ति, तस्यैव स्त्रीलिंगे रूपमस्ति उस्रा इति। पुनः का उस्रा इति स्थितिः अस्ति। अत्र गुणे कृते कोस्रा इति रूपं भवति। यदि उस्य पदान्तात् इत्यस्मिन् सूत्रे अपदान्तात् इति पदं न स्यात् तदा अवर्णात् उसी परे पूर्वपरयोः स्थाने पररूपम् एकादेशः स्यात् इत्यर्थस्य सत्वेन का उस्रा इत्यत्र अवर्णात् उस् इति परः अस्ति, उस्रा इत्यत्र उस् अस्ति। तस्मात् अत्रापि पररूपं स्यात्, तेन कुस्रा इति असाधुः प्रयोगः स्यात्। अतः
अस्मिन् सूत्रे अपदान्तात् इति पदं देयम् इति भाष्यकृद्भिः प्रोक्तम्। अत्र पुनः भाष्यकृद्भिः प्रोक्तम् आवश्यकता नास्ति। कुतः? अर्थवत् ग्रहण परिभाषा वर्तते। अत्र उसी उस्य पदान्तात्, अत्र उसी इति विशिष्ट रूपस्य उपादानम् अस्ति। तस्मात् अर्थवत् परिभाषा अत्रापि आगमिष्यति। एवं च अवर्णात् अर्थवती उषि परतः पूर्वपरयोः स्थाने पररूपम् एकादेशः स्यात् इत्यर्थः भविष्यति। ततश्च का उस्रा इत्यत्र यः उस् अस्ति सः अनर्थकः अस्ति। कुतः? समुदायः एव अर्थवान् भवति, तस्य एकदेशः अनर्थकः भवति। यथा राम शब्दस्य रा आ इदं सर्वमपि अनर्थकम् अस्ति, राम इत्येव सार्थकम् अस्ति। तथैव उस्रा इत्यत्र उस् अनर्थकः अस्ति। एवं च का उस्रा इत्यत्र अर्थवान् उस् नास्ति। अतः अत्र उस्य पदान्तात् इत्यस्मिन् सूत्रे अपदान्तात् इति पदाभावेऽपि पररूपं न भविष्यति। ततश्च आदिगुणः इति सूत्रेण गुणे कृते कोस्रा इति रूपस्य सिद्धिः स्यात्। अपदान्तात् इति पदं नावश्यकम् इति भाष्यकृद्भिः प्रोक्तम्। किन्तु तदा भाष्यकृद्भिः प्रोक्तं यदि एवं रीत्या अत्र समाधानं कुर्मः तर्हि भिन्ध्युः छिन्ध्युः इत्यादीनां सिद्धिः न स्यात् इति भाष्यकृद्भिः उक्तम्। उस्य पदान्तात् इत्यस्मिन् सूत्रे यदि अर्थवत् परिभाषायाः प्रवृत्तिं स्वीकुर्मः तर्हि भिन्ध्युः छिन्ध्युः इत्यादौ पररूपं न स्यात्। कुतः? अत्र भिद् धातुः अस्ति, लिङ् भवति, झि भवति, तस्य उस् भवति, पुनः यासुट् आगमः भवति, नुमागमः भवति। भिन्द् यास् उस् सकारस्य लिङ्गः सलोपोऽनन्त्यस्य इत्यनेन सकारस्य लोपः भवति। भिन्द् भिन्द् या उस्। अत्र ते वदन्ति अत्र अस्य सूत्रस्य प्रवृत्तिः न स्यात्। कुतः? या इत्यत्र वर्णः अस्ति, तस्मात् परः उस् अस्ति, एवं च पररूपं भविष्यति। कथम् अत्र दोषः? तर्हि तैः दोषः दत्तः, तस्य अयमेव अभिप्रायः अस्ति। आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वं भवति। अत्र आगम विशिष्टः अस्ति या उस्, तस्मात् या उस् इत्येव अर्थवान् अस्ति। तद्घटकः यः उस् अस्ति सः अनर्थकः अस्ति। एवं च अर्थवत् ग्रहण परिभाषायाः प्रवृत्ति स्वीकारे अत्रापि पररूपं न स्यात्। तेन भिन्ध्युः छिन्ध्युः इत्यादि प्रयोगाणां सिद्धिः न स्यात्। अतः तैः उक्तम् अत्र अर्थवत् ग्रहण परिभाषायाः प्रवृत्ति न कार्या, अपितु अपदान्तात् इति पदं देयम्। अथवा प्रकारान्तरेण समाधानं कर्तव्यं। भिन्ध्युः छिन्ध्युः इत्यादि प्रयोगाणां सिद्धिः यथा स्यात् तदर्थम् अस्मिन् सूत्रे अर्थवत् परिभाषायाः प्रवृत्तिः न स्वीकार्या इति भाष्यकृद्भिः प्रोक्तम्। अनेनापि भाष्येण इदम् आगच्छति आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वं न तु तद्रहितस्य। एवं च अयं न्यायः भाष्य सिद्धः अस्ति। अथवा समुदायो हि अर्थवान् तस्यैकदेशो अनर्थकः इति अनुभव सिद्धः अस्ति अयं न्यायः। तस्मात् अर्थवतः दा शब्दस्य
घुसंज्ञा इति स्वीकारे प्रणिदापयति इत्यत्र दा इत्यस्य घुसंज्ञा न संभवति, दाप इत्यस्यापि घुसंज्ञा न संभवति, ततश्च णत्वम् अपि न संभवति इति स्थितिः अत्र समागच्छति। पुनः केचित् वदन्ति आगम समभिव्याहारे आगम सहितस्यैव अर्थवत्वं भवति न तु तद्रहितस्य इत्यत्र अनुमानं प्रमाणम् अस्ति। किम् अनुमानं? तर्हि अनुमानप्रयोगः अस्ति आगम प्रवृत्ति योग्ये आगम रहितः अनर्थकः तदर्थ विवक्षायां तदरहितस्य अप्रयोगात्। आगम समभिव्याहारे आगम रहितः अनर्थकः भवति, यतोहि तदर्थ विवक्षायां आगम रहितस्य कुत्रापि प्रयोगः न भवति। लोके यस्मिन् अर्थे यस्य शब्दस्य प्रयोगः भवति तस्यैव अर्थबोधकत्वं दृष्टमस्ति, तस्यैव अर्थवत्वम् अस्माभिः दृष्टमस्ति। आगम योग्यः यः शब्दः भवति तस्य आगम रहितस्य लोके कदापि प्रयोगः न भवति। तस्मात् आगम प्रवृत्ति योग्यः यः शब्दः भवति सः आगम विशिष्टः एव अर्थवान् भवति, न तु आगम रहितः। तस्मात् अनेन अनुमानेनापि आगम समभिव्याहारे इति न्यायः सिद्ध्यति। एवं अन्येपि प्रयोगाः सन्ति। तस्मात् आगम समभिव्याहारे इति न्यायः अस्माभिः स्वीकर्तव्यः एव। अस्तु, स्वीकृतं। फलं किम्? अस्य न्यायस्य स्वीकारे फलं किम्? तर्हि फलं भूतिटीकाकारेण प्रोक्तम् अन्वत्र इति फलमस्ति। कथम् अन्वत्र इति फलं? तर्हि अत्र एवं व्यवस्था अस्ति। उय् इति निपातः अस्ति, उ इति इत्यपि निपातः अस्ति, उ चादिगणे तस्य पाठः अस्ति। तेन सह नया न इत्यस्य समासः भवति। तेन न उ अनु इति रूपं भवति। पुनः अनु अत्र इति स्थितिः भवति। अनु अत्र इत्यत्र अनु इत्यत्र यः उकारः अस्ति तस्य स्थाने इको यणचि इति सूत्रेण यणादेशे कृते अन्वत्र इति प्रयोगः सिद्ध्यति। किन्तु अत्र प्रश्नः अस्ति, अनु अत्र इति अवस्थायां निपात एका जनाङ् इति सूत्रेण अनु इत्यत्र यः उकारः अस्ति तस्य प्रगृह्य संज्ञा स्यात्। ततश्च पुलुत प्रगृह्या अचिनित्यम् इत्यनेन प्रकृतिभावः स्यात्। ततश्च अनु अत्र इति प्रयोगः भवेत्, अन्वत्र इति प्रयोगः कथम्? तदा अत्र इदं चिन्तनीयम्। निपात एका जनाङ् इत्यस्मिन् सूत्रे अपि अर्थवत् ग्रहण परिभाषा गच्छति। यतोहि अत्र निपात पदं विशिष्ट रूपोपादानम् अस्ति। अतः यत्र निपात पदं भवति तत्रापि अर्थवत् ग्रहण परिभाषा गच्छति। यतोहि निपात पदं यथा अग्निपदं अग्नित्वेन रूपेण अग्निशब्दत्वेन रूपेण अग्निशब्दस्य बोधकं भवति अग्निर्ढक् इत्यादौ,
तथैव निपातपदमपि चत्वेन उत्वेन रूपेण सकल निपातानां बोधकं भवति। आनपूर्वी विशिष्टानामेव बोधकं भवति निपातपदम्, अतः अत्रापि विशिष्ट रूपस्य उपादानम् अस्ति, तस्मात् अर्थवत् ग्रहण परिभाषा अस्मिन् सूत्रे आगच्छति। एवं च सार्थकानाम् एव चादीनां प्रगृह्य संज्ञा भवति, न तु निरर्थकानां। ततश्च अनु अत्र इत्यत्र यदा आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वम् अंगीक्रियते तदा अनुघटकः उ निरर्थकः अस्ति। सार्थकः कः अस्ति? अनु, सः एकाच नास्ति। यश्च एकाच अस्ति उ सः निरर्थकः अस्ति। तस्मात् अत्र प्रगृह्य संज्ञा न भवति, ततश्च प्रकृति भावोपि न भवति। एवं च अत्र प्रकृति भावः न भवति, अपितु यणादेशः भवति। तेन अन्वत्र इति इष्टस्य प्रयोगस्य सिद्धिः भवति। एवं च अन्वत्र इति इत्यादि प्रयोगाणां सिद्धये अयं न्यायः स्वीकर्तव्यः। एवमेव रामाणाम् इत्यपि अस्य न्यायस्य फलम् अस्ति। कथं? तर्हि अत्र एवम् अस्ति, राम इति प्रातिपदिकम् अस्ति, तस्मात् आम प्रत्यये कृते राम आम इति स्थितिः भवति। पुनः ह्रस्वनद्यापो नुट् इत्यनेन नुडागमः भवति। राम नाम इति स्थितिः भवति। यदि आगम समभिव्याहारे आगम रहितस्य यदि वयं सार्थकत्वं स्वीकुर्मः, ततश्च नाम इत्यत्र आम इत्यस्यापि अर्थवत्वं स्वीकर्तव्यं स्यात्। एवं च रामन् आम इत्यस्याम् अवस्थायाम् अजादि प्रत्यये परे पूर्वस्य भासंज्ञा स्यात्। ततश्च अल्लोपोनः इत्यनेन अकारस्य लोपः स्यात्। लोपः तु अत्र इष्टः नास्ति। तस्मात् आगम समभिव्याहारे आगम विशिष्टस्यैव अर्थवत्वं स्वीकर्तव्यम्। एवं च नाम इत्येव अर्थवान् अस्ति, पुनः अर्थवान् एव प्रत्ययः भवति, तस्मात् नाम इत्येव प्रत्ययः अस्ति, सः तु अजादिः नास्ति। अतः पूर्वस्य भासंज्ञा अपि न भवति, तेन अल्लोपस्य प्रसंगः एव नास्ति। तेन रामाणाम् इति प्रयोगस्यापि सिद्धिः भवति। एवं च अन्वत्र रामाणाम् इत्यादिकम् आगम समभिव्याहारे इत्यस्यैव फलम् अस्ति। अत्र केचित् वदन्ति इदं फलद्वयम् अपि अत्र न सम्भवति। कुतः? ते वदन्ति अनु इत्यत्र यः समासः कल्पितः आदौ तु सः समासः एव दुर्लभः अस्ति। कुतः? वैयाकरणानां मते निपातानां द्योतकत्वम् अंगीकृतम् अस्ति। निपातानां वाचकत्वं वैयाकरणनिकाये नाङ्गीक्रियते। ततश्च अत्र न अपि निपातः अस्ति, पुनः उ अपि निपातः अस्ति। एवं च उभयोः अपि द्योतकत्वम् अस्ति। ततश्च वाचकत्वं नास्ति। वाचकत्वं नास्ति चेत् सामर्थ्यम् एव न सम्भवति।
यदा च एकार्थी भावरूपं सामर्थ्यं भवति तदा एव समासः भवति। अत्र तु निरर्थकयोः द्वयोः मध्ये एकार्थी भावरूपं सामर्थ्यमेव न सम्भवति, तर्हि कथम् अत्र समासः स्यात्? ततश्च अनु इति समासः एव दुर्लभः अस्ति, तर्हि परम् अत्र यणकारे अनु इत्येव न भविष्यति, तर्हि अन्वत्र इति प्रयोगस्य का कथा? किन्तु इदम् अनुचितम् अस्ति। कुतः? निपातानां द्योतकत्वमपि अङ्गीक्रियते, वाचकत्वमपि अङ्गीक्रियते। अतः द्योतकत्वं कुत्र भवति? यत्र तदर्थस्य बोधकं किमपि सार्थकं शब्दस्वरूपं भवति, न अस्वः अनस्वः इत्यादौ द्योतकत्वम् अङ्गीकर्तुं शक्यते, यतोहि तत्र अपरः वाचकः अश्वशब्दः अस्ति। किन्तु यत्र उभयोः निपातयोः एव प्रयोगः अस्ति तत्र द्योतकत्वं स्वीकर्तुं न शक्यते। तत्र तयोः उभयोः अपि वाचकत्वं स्वीकर्तव्यम्, तस्मात् वाचकत्वं भवति। ततश्च तत्र एकार्थी भावरूपं सामर्थ्यं सम्भवति, एवं च समासोऽपि सम्भवति। अतः अन्वत्र इति प्रयोगः भवति। तस्य साधनाय अस्माभिः अयं न्यायः स्वीकर्तव्यः। एवं रामाणाम् इति प्रयोग विषये अपि बहूनाम् अत्र प्रश्नः अस्ति यत् अयमपि प्रयोगः आगम समभिभ्याहारे इति न्यायस्य फलं भवितुं नार्हति। कुतः? ते वदन्ति सन्निपात परिभाषया अत्र अल्लोपो नः इत्यनेन अकारस्य लोपः न भविष्यति। अतः सन्निपात परिभाषया रामाणाम् इति प्रयोगस्य सिद्धिः संभवति। अतः अस्य न्यायस्य कापि आवश्यकता नास्ति इति केचन वदन्ति। किन्तु इदमपि कथनम् अनुचितम् अस्ति। कुतः? नामी इति सूत्रेण अस्याः परिभाषायाः अनित्यत्वं ज्ञापितम् अस्ति। अतः अनित्यत्वात् रामाणाम् इत्यत्र अप्रवृत्तौ अल्लोपः भवितुम् अर्हति। तत् संरक्षणाय आगम समभिभ्याहारे इति न्यायः अस्माभिः अवश्यं स्वीकर्तव्यः। एवं केचित् वदन्ति भूयात् इति प्रयोगः आगम समभिभ्याहारे इति न्यायस्य फलमस्ति। तेषाम् अभिप्रायः अस्ति यत् भूयास्ति इति स्थितौ इकारस्य लोपे भूयास्ता इत्यस्याम् अवस्थायां हलङ्ग्याभ्यो दीर्घात् श्रुतिस्य प्रक्तं हल इत्यनेन सूत्रेण तकारस्य लोपः स्यात्। यतोहि भूयास् इति हलन्तमस्ति, पुनः ता ती संबंधी अपृक्तं हल अस्ति, एवं च तस्य लोपः स्यात्। अतः तलोपः नेष्टः। तदर्थम् आगम समभिव्याहारे आगम विशिष्टस्य अर्थवत्वं स्वीकर्तव्यम्। ततश्च हलङ्ग्याभ्यो दीर्घात् श्रुतिस्य प्रक्तं हल इत्यस्मिन् सूत्रे सुतिसि इति विशिष्टरूपस्य उपादानम् अस्ति। एवं च सुतिसि संबंध अर्थवतः तेः
अप्रक्तस्य हलः तेन लोपः भविष्यति। भूयास्ता इत्यत्र यः ता अस्ति सः अत्र अर्थवत् किम् अस्ति? यास्ता इत्येव अर्थवत् अस्ति, केवलं ता अर्थवान् नास्ति। एवं च अर्थवान् अस्ति यास्ता, सः हलन्तात् परः नास्ति। यश्च हलन्तात् परः अस्ति ता, सः अर्थवान् नास्ति। एवं च अत्र तकारस्य लोपः न भवति। एवं च लिङ्गः सलोपो नन्त्यस्य इत्यनेन सकारस्य लोपे सति भूयात् इति प्रयोगः सिद्ध्यति। तस्मात् भूयात् इति प्रयोगस्य साधनाय आगम समभिभ्याहारे आगम विशिष्टस्य अर्थवत्वं स्वीकर्तव्यम् इति केचित् वदन्ति, किन्तु तेषाम् इदं कथनं युक्ति संगतं नास्ति। कथं? तर्हि चिन्तयन्तु भवन्तः। अत्र हलङ्ग्याभ्यो दीर्घात् श्रुतिस्य प्रक्तं हल् इत्यस्मिन् सूत्रे विचारः अस्ति। तत्र आवन्तस्य उदाहरणमस्ति रमा, नियन्तस्य उदाहरणमस्ति गौरी। तत्र किम् अस्ति? आवन्त तदादिः कथं भूता भवति? तर्हि लुप्यमानप्रत्ययावयवैः अघटितः भवति आवन्त तदादिः। यथा रमा सा इति स्थितिः अस्ति। अत्र आवन्त तदादिः अस्ति रमा, लुप्यमानः अस्ति सा, तस्य अवयवेन अघटितः अस्ति। तथैव गौरी सा इत्यत्र ण्यन्त तदादिः अस्ति गौरी, लुप्यमानः अस्ति सा, तदवयवेन अघटितः अस्ति गौरी। एवं च ज्ञन्त साहचर्यात् आवन्त साहचर्यात् यत्र हलन्त तदादिः लुप्यमानावयवेन अघटितः स्यात्, तथा भूतात् हलन्त तदादेः परस्य सूतिसि संबन्धिनः अप्रक्तस्य हलः लोपः भवति। यथा लिट् धुक् इत्यादि। भूयास्ता इत्यत्र लुप्यमानः अस्ति तेः तकारः, तदवयवः यास् अपि अस्ति, तदवयवेन तेन घटितः एव अस्ति हलन्त तदादिः भूयास् इति। तस्मात् तत्र यदागम आगम समभिभ्याहारे आगम विशिष्टस्यैव अर्थवत्वम् इति न्यायः भवेत् अथवा न भवेत्, अत्र लोपः न भविष्यति। तस्मात् भूयात् इति उदाहरणं न संभवति। एवमेव केचित् भूयास्ताम् इति उदाहरणं प्रयच्छन्ति, केचित् च एधिशीष्ट इति उदाहरणं प्रयच्छन्ति, किन्तु इदम् उदाहरणम् अपि न संभवति। परन्तु अन्वत्र रामाणाम् इत्यत्र दोषः अस्ति। अतः आगम समभिव्याहारे आगम विशिष्टस्य अर्थवत्वम् अस्माभिः अवश्यं स्वीकर्तव्यम्। तस्मात् प्रनिदापयति इति स्थितौ दाप इत्यस्यैव अर्थवत्वम् अस्ति, दा इत्यस्य अर्थवत्वं नास्ति। एवं च अर्थवतः दा शब्दस्य घुसंज्ञा इति स्वीकारे न दापः घुसंज्ञा संभवति न दा इत्यस्य घुसंज्ञा संभवति, ततश्च अत्र णत्वमपि न संभवति। एवं च प्रणिदापयति इति प्रयोगस्य सिद्धिः कथं भवेत् इति दोषः अस्ति। तदर्थं यदागम परिभाषा स्वीकर्तव्या।
इति आचार्याणाम् अभिप्रायः अस्ति। किन्तु अन्ये वदन्ति यत् इदम् अवतरणं नैव सम्भवति। कुतः न सम्भवति? तर्हि केषाञ्चित् अभिप्रायः अस्ति, अवयवाः समुदायभिन्नाः न भवन्ति। अवयवाः समुदायभिन्नाः न भवन्ति इति केषाञ्चित् अभिप्रायः अस्ति। तस्मात् दापः भिन्नः, दाप इत्यस्मात् भिन्नः दा नास्ति। एवं च यदि दापि अर्थवत्वम् अस्ति तर्हि दा इत्यत्रापि अर्थवत्वम् अस्ति। पुनः दात्वं तु तत्र अस्त्येव, अतः अत्र दा इत्यस्य दाप घटकस्य दा इत्यस्य अर्थवत्वात् दा रूपत्वात् च घुसंज्ञा भविष्यति। ततश्च णत्वं सुलभमस्ति, परिभाषायाः कापि आवश्यकता नास्ति इति केचित् वदन्ति, किन्तु तेषां मतं नोचितम्। यतोहि अर्थवत्वम् अत्र किम् अस्ति? तर्हि अत्र अर्थवत्वम् अस्ति अर्थविषयक बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्व प्रतियोगिक पर्याप्त्यनियोगितावच्छेदक धर्मवत्वम्। अर्थ विषयक बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्व प्रतियोगिक अनियोगितावच्छेदक धर्मवत्वम् अर्थवत्वम्। इदम् अर्थवत्वं दापि एव अस्ति, दा इत्यत्र नास्ति। कथं? तर्हि चिन्तयन्तु। दाप् अर्थविषयक बोधजनको भवतु इति अस्माकं तात्पर्यं भवति। आगमसमभिव्याहारे किं तात्पर्यं भवति? दाप् अर्थविषयक बोधजनको भवतु। इदं तात्पर्यं अर्थ विषयक बोधजनकत्व प्रकारकम् अस्ति। अर्थ पुनः अत्र तात्पर्ये दाप् इति विशेष्यम् अस्ति। एवं च अर्थ विषयक बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्वं दापि अस्ति। केन संबंधेन? तर्हि पर्याप्ति संबंधेन दापि अस्ति। एवं च अर्थ विषयक बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्व प्रतियोगिक पर्याप्तेः अनियोगिता अस्ति दापि। अनियोगितावच्छेदकम् अस्ति दाप वृत्तितृत्वम्। एवं च अर्थ विषयक बोधजनकत्व प्रकारक तात्पर्य विशेष्यत्व प्रतियोगिक पर्याप्त्यनियोगितावच्छेदकम् अस्ति दाप वृत्तितृत्वम्। तच्च दापि एव अस्ति, तादृश धर्मवत्वं तृत्व विशिष्टत्वं दापि एव अस्ति, दा इत्यत्र नास्ति। एवं च दा इत्यस्य नैव घुसंज्ञा संभवति, न वा दाप इत्यस्य घुसंज्ञा संभवति। अतः इयं परिभाषा अंगीकर्तव्या। यदा च इयं परिभाषा आगच्छति तदा अस्याः परिभाषायाः अर्थः अस्ति यम् उद्दिश्य आगमः भवति सः तस्य अवयवः भवति। अतः तद्बोधकेन शब्देन तस्यापि ग्रहणं भवति। एवं च अर्थात् दापि दात्वम् अतिदिश्यते। तेन दाधाघ्वदाप् इति सूत्रस्थेन दा इत्यनेन दापः अपि ग्रहणं भवति। एवं च यतोहि तत्रापि आरोपितं दात्वम् अस्ति, अर्थवत्वं तु तत्र अस्त्येव। एवं च अनया परिभाषया दाधाघ्वदाप् इति सूत्रस्थेन दा शब्देन दापः अपि ग्रहणं भवति। तेन दापः घुसंज्ञा भवति। तेन नेर गद नद
पद पत घुमास्यति हन्ति इति सूत्रेण णत्वं सिद्ध्यति। एवं च प्रणिदापयति इत्यादि इष्टानां प्रयोगाणां सिद्धिः भवति। एवं अत्र संक्षेपेण अवतरण विषये कश्चित् विचारः अस्ति। मया यथामति अयं विचारः समुपस्थापितः अस्ति। अत्र विद्वांसः इतः अधिकमपि वक्तुं शक्नुवन्ति। कालः सम्पन्नः अस्ति, अतः पूज्यानां गुरूणां मिश्रमहोदयानां श्रीचरणेषु वाक्पुष्पाञ्जलिं समर्प्य अहम् अत्रैव विरमामि। नमः सर्वेभ्यः। हेलो, एंड कर दें? अच्छा, ठीक।